रामाय रामभद्राय रामचन्द्राय वेधसे नाथाय रघुनाथाय सीतायाः पतये नमः। नमो नमो नाथ नमो नमस्ते, नमो नमो राम नमो नमस्ते। पुनः पुनस्ते चरणारविन्दं नमामि नाथेति नमन् सरे मे। ಕೋದಂಡರಾಮಸ್ವಾಮಿನೇ ನಮೋ ನಮಃ. ಶ್ರೀರಾಮಚಂದ್ರದೇವರ ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ವಾರ್ಷಿಕ ಬ್ರಹ್ಮೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿಯ ಘಟ್ಟವನ್ನು ಸೇರಿದಂತಹದ್ದಾಗಿದೆ. ಸ್ವಾಮಿಯ ವಾರ್ಷಿಕ ಬ್ರಹ್ಮೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಕಟ್ಟ ಕಡೆಯಲ್ಲಿ ನಡೆಸ್ತಕ್ಕಂತಹ ಚಕ್ರ ಸ್ನಾನ ಅನ್ನತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ ಸುಸ್ವಾಗತ. ಕಲಶ ಪೂಜೆಯನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವೈಖಾನಸ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಪುಣ್ಯಾಹವಾಚನಾದಿ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ನಡೆಸಿ ಅತ್ಯಂತ ಆದರದಿಂದ ಲಕ್ಷ್ಮಣ ಸೀತಾ ಸಹಿತನಾಗಿರ್ತಕ್ಕಂತಹ ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ಉತ್ಸವ ವಿಗ್ರಹಗಳು, ಪಕ್ಕದಲ್ಲಿಯೇ ಸುದರ್ಶನ ಚಕ್ರ, ಇವುಗಳೆಲ್ಲದರ ಪೂಜೆಯನ್ನು ಮಾಡತಕ್ಕಂತಹದ್ದು. ಎಲ್ಲರಿಗೂ ಕೂಡ ಅಭಿಷೇಕವನ್ನು ಮಾಡಿ ಕಟ್ಟ ಕಡೆಯಲ್ಲಿ ಚಕ್ರಕ್ಕೂ ಕೂಡ ವಿಶೇಷವಾಗಿರತಕ್ಕಂಥ ಸುದರ್ಶನ ಚಕ್ರಕ್ಕೂ ಕೂಡ ಅಭಿಷೇಕವನ್ನು ಮಾಡಿದಂಥವರಾಗಿ ಕಟ್ಟ ಕಡೆಯಲ್ಲಿ ಪುಷ್ಕರಣಿಯಲ್ಲಿ ಅದನ್ನು ಹಿಡಿದುಕೊಂಡು ಮುಳುಗು ಹಾಕ್ತಕ್ಕಂತಹದರೊಂದಿಗೆ ಚಕ್ರಸ್ನಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯ ಪರಿಸಮಾಪ್ತಿ ಆಗ್ತದೆ. ಚಕ್ರಸ್ನಾನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿ ಆಗ್ತಾ ಇದ್ದಂತೆಯೇ ಬ್ರಹ್ಮೋತ್ಸವದ ಪರಿಸಮಾಪ್ತಿ ಅನ್ನತಕ್ಕಂಥದ್ದು ರಾತ್ರಿಯ ವೇಳೆಯಲ್ಲಿ ಧ್ವಜ ಅವರೋಹಣವನ್ನು ಮಾಡುವುದರೊಂದಿಗೆ ಮುಗಿಯುತ್ತದೆ. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ಸ್ವಾಮಿಯ ಶ್ರೀರಾಮಚಂದ್ರ ದೇವರ ಬ್ರಹ್ಮೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ನಡೆದಿದೆ. ನಡೆದಿರ್ತಕ್ಕಂತಹ ಈ ಉತ್ಸವದಲ್ಲಿ ಎಲ್ಲ ಭಕ್ತರು ಕೂಡ ಬಹಳ ಆನಂದದಿಂದ ಪಾಲ್ಗೊಂಡಿದ್ದಾರೆ. ಎಲ್ಲರಿಗೂ ಕೂಡ ವಿಶೇಷವಾಗಿರತಕ್ಕಂತಹ ಆನಂದ, ಆ ಆನಂದವನ್ನು ಹೊರಹಾಕಲಿಕ್ಕಾಗಿ ಒಂದು ಉತ್ಸವವನ್ನು ಮಾಡಬೇಕು. ಅದೇ ಓಕಳಿ ಆಟ ಅಂತ ಹೇಳ್ತಾರೆ. ಕಟ್ಟ ಕಡೆಯ ಓಕಳಿ ಆಟ. ಈ ಓಕಳಿ ಆಟವನ್ನು ಆಡುವುದರ ಮುಖಾಂತರ ಆನಂದವನ್ನು ಭಕ್ತರು ವ್ಯಕ್ತಪಡಿಸುತ್ತಾರೆ. ಅದೇ ನಿಟ್ಟಿನಲ್ಲಿ ಈಗಲೂ ಕೂಡ ಈ ಚಕ್ರಸ್ನಾನ ಅನ್ನುವ ಕೈಂಕರ್ಯ ಮಾಡಲಾಗುತ್ತದೆ. ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಅಸ್ತು ಪ್ರಿಯತಾಂ ಪ್ರಜಾಪತಿಃ ಶುಭಾನಿ ವರ್ಧಂತಾಂ ವರ್ಧಂತಾಂ ಶುಭಾನಿ ಸಾಮ್ಯಂತಾಯೇತಯಃ ವರ್ಧಂತಾಂ ವರ್ಧಂತಾಂ ಶುಭಾನಿ ಸಾಮ್ಯಂತು ಘೋರಾಣಿ ಸಾಮ್ಯಂತು ಪಾಪಾನಿ ಸಾಮ್ಯಂತ್ವಾಯೇತಯಃ ಶುಭಾನಿ ವರ್ಧಂತಾಂ ವರ್ಧಂತಾಂ ಶುಭಾನಿ ಅತೋ ದೇವಾವಂತನೋ ಯಥೋ ವಿಶ್ವರ್ವಿಚಕ್ರಮೇ ದಿವ್ಯಾ ಸಪ್ತನಾಮಭಿಃ ವಿಶ್ವರ್ವಿಚಕ್ರಮೇ ತ್ರೇಧಾನಿ ದೇವರೋ ತ್ರೀಣಿಪದಾವಿಚಕ್ರಮೇ ವಿಷ್ಣುರ್ಗೋಪಾದಾಭ್ಯಃ ಧರ್ಮಾಣಿ ಧಾರಯन् ಕರ್ಮಾಣಿ ಭಕ್ತರಯಥೋ ವ್ರತಾನಿ ಭಕ್ಪದೇ ಯಜ್ಞಸ್ಸಖಾ ವಿಷ್ಣೋ ಪರಮ ಪರಗೋ ತದಾ ವಕ್ಯಂತ ದೂರಜಃ ದೇವ ಚಕ್ಷುರಾದತೋ ತತ್ಪ್ರಾದೋ ವಿಪನ್ಯವೋ ಜಾಗೃಭಾಗೋ ತತ್ಸಮಿಂದತೆ ವಿಷ್ಣೋರ್ಯತ್ ಪರಮಂ ಪದೋ ವಿನೋದಾತ್ರ ವಿನೋದಾತರತ್ಯ ಪ್ರಿಯೋಸತೆ ವಿನೋದಾ ವೀರವತಿ ಮಿಷನ್ನೋ ದ್ರವಿನೋಧಾರಾಜತೆ ದೀರ್ಘಮಾಯುಃ ವಿನಾಪಶ್ಚಾದಾತ್ ವಿನಾ ಪುರಸ್ತಾತ್ ವಿನೋತ್ತರಾತ್ತಾತ್ ಸವಿದಾಧರಾತ್ತಾತ್ ಸರ್ವತಾದಿಂ ಸವಿತಾನೋ ರಾಸತಾನ್ ದೀರ್ಘಮಾಯುಃ ನಮೋ ಪರ್ಯಾಯಮಾನೋನ್ನಾನ್ ಕೇತೃದ ಮೇ ಚಕ್ರೇ ಭಾಗಂ ದೇವೇಭ್ಯೋ ದದಾತ್ಯಾಯನ್ ಚಂದ್ರಮಾಸ್ತಿರಿತಿ ದೀರ್ಘಮಾಯುಃ ಜಾಪನ ದೇದ ವಿದ್ಯಾ ಪರ ದೇಮೇ ಅಪ್ಯಾಗಾಮ್ಯಾನಿ ಸುಜಾತ ಪೂರ್ವಸೀತಿರಿತಿ ದೀರ್ಘಮಾಯುಃ ದೇವ ವರ್ತಮಾನತ್ತರಂ ಹೇ ಮಂತಾನ್ ಧರಮವದಂತಾನ್ ಆನಂದ್ರಾಗ್ನಿ ಸವಿತಾ ಬೃಹಸ್ಪತಿ ಸತಾಯುಷಾ ವಿಷೇಮಂ ಪುನರ್ತುಃ ದೇವಾವತವತ್ತೋಂ ಯಾರತ್ರೋ ದೇವೀರದರಾತ್ರ ವಿಟ್ಟಾಃ ಪರಸ್ತಾದಂವತ್ಸರ್ಯಮೃತಗ್ರಸ್ವಸ್ತಿ ಹಿರಣ್ಯಂದ್ರಗಬಾನ್ನಪಾತ್ಯೇತು ಹಿರಣ್ಯವನ್ನಃ ಯಾತ್ಪರ್ಯೋಣೇ ನಿಷದ್ಯಾ ಹಿರಣ್ಯದಾದತ್ಯನ್ನಮಸ್ಮೈ ಪ್ರತ್ಯಾಮಸ್ತೋಮೋ ತನುಜಾಮವಾಜಮಾನೋ ಮಂತ್ರೋ ಜನದೇಹೋಪಜಾತ ಸೋಣವಕ್ಕುಮದಗೋಟ್ವಂತರಾ ಭೂತಾಂ ಸೋಸ್ವಿನೋ ಕಾಮಮಪ್ರಾಹ ರ್ಢನ್ವಾ ವಿನನ್ವಾ ಪುನರಾಗಾ ಪುನನ್ನವಾ ಸರ್ವಾಂಗ ಸರ್ವಂ ಚಕ್ಷುಸ್ಸರ್ವಮಾಯಶ್ಚ ದೇಮಿದೋ ಜಮನಂ ಬೃಹಸ್ಪತಿಮಿಂ। अग्निमिन्द्रन्दानाय चोदया विष्टकुं सरस्वतीकुं सवितारं च वाजिनो स्वामगो राजानं वरुणमग्निमन्वारभामहे आदित्यान् विष्टकुं सूर्यं ब्रह्माणं च बृहस्पतिं इन्द्रावरुणादो मनसमतृप्तं राजस्पोषं यजमानेषु धत्तामुष्टुम्भोजमस्पादत्वं दीर्घायत्वाय प्रचरदन्नायुः सृज आनिर्यायत्र जम्बजोदरतृभ्यो ददाति नामृतत्वमान् भवन्ति सत्याः समितामि तद्रो गङ्गोर्यादने बाले जाराकाया सरस्वती वोतके वरुणानीं स्वस्तके यस्त्वा हृदा किरणा मन्यमानामर्त्यं मर्त्यो जोहवेमे जातवेदोषोऽस्पाददेहि प्रजाभिरप्यमृतत्वमस्य कृते जातवेदमुलोकमग्ने गणवत्यानां सुमित्रं वीरवन्तं गोमन्तकं प्रेम न ददे स्वस्ति प्रजां मे गोपायामृतत्वाय जीवते निष्ठमानाञ्चामृते सत्ये प्रतिष्ठिता रामाणं प्रथेवेञ्जामने चतुरमाणमतिरिगो सुप्रणीते देवेन्नावक्त्वरित्रामणाकतमस्रवन्ती मारुहेम स्वस्तके शतायुधाय शतवीर्याय चतोतजेऽभिमाचिजाहे सुरदाजीतानिन्द्रोणे शततिविदानि विश्वा दक्षिणावधामिति मानचित्रा दक्षिणावधां दिवि सूर्यासः दक्षिणावन्तोऽमृतं भजन्ते दक्षिणावन्तः प्रचरन्त आयुः भद्रं करणे विष्णुजामरेवाः भद्रं पश्येमाक्षिपरचचित्रा श्रीरङ्गे दुष्टवाङ्दुस्तरणविषयम देवहितं यदायुः शतमिन्नतरजां दिरेवाचित्राणश्चक्राचरसन्तनूना स्वयत्र पितरो भवन्ति मानो मध्यारीषदायुर्गन्तोः अतिदित्योरतिथिरन्तरिक्षमतितरमाता स पिता स पुत्रः ते देवादिति पञ्चजनातिथ्यातवदित्यरित्वम् यत्पुण्यं नक्षत्रं तत्पक्कुरु वीरावप्युडाम् यदा वै सूर्य उदेति अथ नक्षत्रं नजते तावत् सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् गृहीतत्कारी स्यात् पुण्याः एव कुरुते। ॐ भूः। मया पूर्वोक्तेवं शिष्टायामस्यां सुपतिदौ अस्य देवदेवस्य भगवतो नारायणस्य श्रीपद क्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत श्री कोदण्डरामस्वामिनः नवान्निकमहोत्सवान्ते नवमेहनि प्रातः नवमेहनि मध्याह्नकाले स्वामिनः औवृतोत्सवाख्यञ्चकर्मणि स्थलशुच्यर्थं द्रव्यशुच्यर्थं मण्डपशुच्यर्थं सर्वोपणशुच्यर्थं पुण्याहं भवन्तो ब्रुवन्तु कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु बृहस्पतिर्ददातु। अद्य मया पूर्वोक्तेवं विशिष्टायामस्यां सुपतिदौ अस्य देवदेवस्य श्रियपदे पुरुषोत्तमस्य श्री सीता लक्ष्मण हनुमत्समेत श्री कोदण्डरामस्वामिनः नवान्निकमहोत्सवान्ते नवमेहनि स्वामिनः औपृतोत्सवाख्यञ्चकर्मणि स्थलशुच्यर्थं द्रव्यशुच्यर्थं मण्डपशुच्यर्थं पुण्याहं स्वस्तिं भवन्तो ब्रुवन्तु पुण्याहं स्वस्तिं भवन्तो ब्रुवन्तु पुण्याहं स्वस्तिं भवन्तो ब्रुवन्तु स्वस्ति मित्रं देवं मित्रधेयन्नोऽस्तु वीराः। ॐ भूः। अद्य मया पूर्वोक्ते विशिष्टायामस्यां सुपतिदौ अस्य देवदेवस्य भगवतो नारायणस्य श्री सीता लक्ष्मण हनुमत्समेत श्री कोदण्डरामस्वामिनः नवान्निक महोत्सवे नवमेहनि स्वामिनः औवृतोत्सवाख्यञ्चकर्मणि स्थलशुच्यर्थं द्रव्यशुच्यर्थं मण्डपशुच्यर्थं सर्वोपणशुच्यर्थं पुण्याहं वृद्धिं भवन्तो वृद्धिं आपोहि भवस्तानभूच्छेददातना यावत्यवनमारदत्तस्य भारयते हनः तस्मा रङ्गवामभोजचक्रराजन्वधा येन देवा पवित्रेण सदा सहस्रधारेण प्रजापत्या पवित्रा हिरण्मयो ब्रह्मविदो वजा ब्रह्म पुणीमहे इन्द्रस्तु नेतीतहमा पुनातु सोमस्यारुणः यो राजा प्रवृणाभिः पुनातु जातवेदा मोक्षयन्त्या पुनातु योरावृणीमहे यज्ञाय यज्ञपरजे देवे सुस्थिरस्तु नः मानुषेभ्यः भेषजो अस्तु द्विपदे चतुष्पदे। ॐ शान्तिः शान्तिः शान्तिः। देवात्मजो मार्जयन्तां दक्षिणायां हिमाता पितरो मार्जयन्तां गृह पदवो मार्जयन्तामृत्यां दिश्यावोदरजो वनस्परजो मार्जयन्तां संवत्सरकृतिर्मार्जयन्तां मार्जयन्तां शुभं शुभं वरुणाय नमः विष्वक्सेनाय नमः वनपाद्यार्घ्याय मन्दोर्पयामि वरुणाय नमः विष्वक्सेनाय नमः सर्वोपचारान् समर्पयामि विराजकमिदास्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। ఓం భూః अस्यां सुपतितो द्रव्याराधनं करिष्ये। सृजमावाहयामि आवाहितदेवताभ्यो नमः। आदरं समर्पयामि, पारयोः वाक्यं समर्पयामर्घ्यं समर्पयामि, आचमनीं समर्पयामि, पुण्यपुष्पैः पूरयामि, दिव्यश्रीचन्द्रं समर्पयामि, परिमलधूपमाग्रापयामि। परिमलधूपमाग्रापयामि, दीपं दर्शयामि, भास्करो महादेवोऽयं समर्पयामि, आचवर्यं समर्पयामि, फलोपहारं निवेदयामि, पाणीयं समर्पयामि, ताम्बूलं समर्पयामि, आचमनीयं समर्पयामि, कर्पूरनीराजनं दर्शयामि। दाशरथाय विद्महे सीतावल्लभाय धीमहि राम प्रचोदयात्। अयोनिजायै विद्महे रामपत्नी च धीमहि सीता प्रचोदयात्। राम अनुजाय विद्महे ऊर्मिलानादाय धीमहि लक्ष्मण प्रचोदयात्। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि हनुमत् प्रचोदयात्। ರಾಮಾಯ ರಾಮಭದ್ರಾಯ ರಾಮಚಂದ್ರಾಯ ವೇಧಸೆ ನಾಥಾಯ ರಘುನಾಥಾಯ ಸೀತಾಯಾಃ ಪತಯೇ ನಮಃ. ಶ್ಯಾಮಂ ಸ್ಮಿತಾಸ್ಯಂ ಪೃಥುದೀರ್ಘಹಸ್తం ಸರೋಜನೇತ್ರಂ ಗಜರಾಜಯಾತ್ರಂ ವಪುರ್ಜಗನ್ಮಂಗಳಮೇಷದೃಗ್ಭ್ಯಾಂ ಚಿರಾದಯೋಧ್ಯಾಧಿಪತೇ ಸೇವೆ. ಅಯೋಧ್ಯಾಧಿಪತಿಯಾದಂತಹ ಶ್ರೀರಾಮಚಂದ್ರ ಕೋದಂಡಪಾಣಿ ಆ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಉತ್ಸವ ಬ್ರಹ್ಮೋತ್ಸವ, ಬ್ರಹ್ಮದೇವರು ಮುಂದೆ ನಿಂತು ನಡೆಸಿದಂತಹ 9 ದಿನಗಳ ಗಟ್ಟಲೆ ವಾಹನ ಸೇವೆಗಳನ್ನು ಪಡೆದುಕೊಂಡಿರತಕ್ಕಂತಹ ಉತ್ಸವ, ಆ ಉತ್ಸವದ ಅವಭೃತ ಸ್ನಾನ ಸಂದರ್ಭ ಇದು. ಚಕ್ರಸ್ನಾನ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯ ಆರಂಭಗೊಂಡಿದೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ನೆರವೇರಿಸಿದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವುದರ ಮುಖಾಂತರ ಇಷ್ಟೂ ದಿನಗಳು ವಾಹನ ಸೇವೆಗಳಲ್ಲಿ ಪಾಲ್ಗೊಂಡರೆ ಯಾವ ಪುಣ್ಯವನ್ನು ಸಂಪಾದಿಸಬಹುದು, ಆ ಪುಣ್ಯವನ್ನು ಕೇವಲ ಚಕ್ರಸ್ನಾನ ಅವಭೃತ ಸ್ನಾನ ಸಂದರ್ಭದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವುದರ ಮುಖಾಂತರ ಸಂಪಾದಿಸಬಹುದು ಅನ್ನುವಂತಹ ಧರ್ಮ ಸೂಕ್ಷ್ಮವನ್ನು ತಿಳಿದಂತಹ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಅಹಮಹಮಿಕೆಯ ತಾನು ಮುಂದೆ ಎಂಬುದಾಗಿ ಬಂದಿದ್ದಾರೆ. ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳಲಿಕ್ಕೆ ಅತ್ಯಂತ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ಸಿದ್ಧಪಡಿಸಿರತಕ್ಕಂತಹ ಈ ವಿಶಿಷ್ಟವಾಗಿರತಕ್ಕಂತಹ ಚಕ್ರಸ್ನಾನ ಕಾರ್ಯಕ್ರಮ ಅದನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಬಹಳ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ಸಿದ್ಧಪಡಿಸಿದ್ದಾರೆ. ಶ್ರೀರಾಮಚಂದ್ರನ ಅತ್ಯಂತ ಪ್ರೀತಿಗೆ ಪಾತ್ರರಾಗಿರತಕ್ಕಂತಹ ಸೀತಾದೇವಿ, ಲಕ್ಷ್ಮಣ ಇವರು ಕೂಡ ಇರುವಂತಹವರಾಗಿದ್ದಾರೆ. ಉತ್ಸವ ಮೂರ್ತಿಯ ರೂಪದಲ್ಲಿ ಪಕ್ಕದಲ್ಲಿಯೇ ಸುದರ್ಶನ ಚಕ್ರ, ಸುದರ್ಶನ ಮಹಾಜ್ವಾಲ, ಸೂರ್ಯಕೋಟಿ ಸಮಪ್ರಭ, ಅಜ್ಞಾನಾಂಧಸ್ಯ ಮೇ ನಿತ್ಯಂ ವಿಷ್ಣೋರ್ ಮಾರ್ಗಂ ಪ್ರದರ್ಶಯ. ಭಗವಂತನ ವೈಕುಂಠದ ಶ್ರೀ ರಾಮಚಂದ್ರನ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಮಾರ್ಗವನ್ನು ತೋರಿಸು ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥಿಸ್ತಕ್ಕಂತಹದ್ದು. ಯಾಕೆಂದರೆ ಮಹಾಜ್ವಾಲ ಅತ್ಯಂತ ಶಕ್ತಿ ಉಳ್ಳಂತಹದ್ದು, ಜ್ವಾಲೆಗಳಿಂದ ಕೂಡಿರತಕ್ಕಂತಹದ್ದು ಸುದರ್ಶನ ಚಕ್ರ, ಕೋಟಿ ಸೂರ್ಯನ ಸಮಾನವಾದಂತಹ ಪ್ರಭೆ ಉಳ್ಳಂತಹದ್ದು ಆ ಸುದರ್ಶನ ಚಕ್ರ. ಅಂತಹ ಆ ಚಕ್ರದ ಅನುಗ್ರಹ ಆಯಿತು ಅಂತಾದರೆ, ಸುದರ್ಶನ ದೇವರ ಅನುಗ್ರಹ ಆಯಿತು ಅಂತಾದರೆ, ಅಜ್ಞಾನದಿಂದ ಅಂಧಕಾರದಿಂದ ಅಜ್ಞಾನವೆಂಬ ಅಂಧಕಾರದಿಂದ ದುಃಖ ಪಡ್ತಾ ಇರತಕ್ಕಂತಹ ನಮ್ಮ ಆ ಅಜ್ಞಾನವನ್ನು ದೂರ ಸರಿಸಿ ಸುಜ್ಞಾನವನ್ನು ನೀಡಿ ಆ ಭಗವಂತನ ತತ್ವಜ್ಞಾನವನ್ನು ನೀಡತಕ್ಕಂತಹದ್ದು ಅತ್ಯಂತ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮ ಅನ್ನತಕ್ಕಂತಹದ್ದು ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಕಪಿಲ ತೀರ್ಥವನ್ನು ಕೂಡ ನಾವು ವೀಕ್ಷಿಸಿದ್ದೇವೆ. ಕಪಿಲ ತೀರ್ಥ, ಕಪಿಲ ಮುನಿಗಳು ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ತಪಸ್ಸನ್ನು ಗೈದು ಶಿವನನ್ನು ಪ್ರತ್ಯಕ್ಷಪಡಿಸಿಕೊಂಡಿರ್ತಕ್ಕಂತಹ ಸ್ಥಳ ಅದು. ಅಂತಹ ಸ್ಥಳದಲ್ಲಿ ನಡೆಸ್ತಕ್ಕಂತಹದ್ದೇ ಆ ವಿಶಿಷ್ಟವಾದಂತಹ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮ. ಸಕಲ ಸಿದ್ಧತೆ ಅನ್ನುವಂತಹದ್ದು ಆಗಿದೆ. ವೈಖಾನಸ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಶ್ರೀರಾಮಚಂದ್ರ ದೇವರಿಗೆ ಚಕ್ರಸ್ನಾನ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಡೆಸ್ತಕ್ಕಂತಹದ್ದು ಅತ್ಯಂತ ವೈಭವದಿಂದ ಅವಭೃತ ಸ್ನಾನವನ್ನು ಆಚರಿಸಿ ಎಲ್ಲ ಭಕ್ತರು, ಅರ್ಚಕರು, ಇದರಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂಥವರೆಲ್ಲರೂ ಕೂಡ ಓಕಳಿಯನ್ನು ಆಡ್ತಕ್ಕಂತಹದ್ದು, ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಆಶೀಸ್ಸನ್ನು ಪಡೆದುಕೊಳ್ಳತಕ್ಕಂತಹದ್ದು ಇದೊಂದು ಅದ್ಭುತವಾದಂತಹ ಕೈಂಕರ್ಯ. ಇಂತಹದರಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳತಕ್ಕಂತಹ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯ ಜೀವಿಗಳು. ಬಹಳ ಸುಂದರವಾಗಿರ್ತಕ್ಕಂತಹ ಪರಿಸರವನ್ನು ನಾವು ನೋಡ್ತಾ ಇದ್ದೇವೆ. ಅತ್ಯಂತ ಮನೋಹರವಾದ ರೀತಿಯಲ್ಲಿ ಅಭಿಷೇಕಕ್ಕೆ ಸಕಲ ಸಿದ್ಧತೆಯನ್ನು ಮಾಡಿರ್ತಕ್ಕಂತಹದ್ದು. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿಕೊಡುತ್ತಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳೋಣ. ಇದು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಕಪಿಲತೀರ್ಥ ಅನ್ನತಕ್ಕಂತಹ ಸ್ಥಳವನ್ನು. ಕಪಿಲತೀರ್ಥ ಇದು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ಆ ಪಕ್ಕದಲ್ಲಿಯೇ ಕಪಿಲ ಮುನಿಗಳು ತಪಸ್ಸನ್ನು ಗೈದು ಮಾಡಿರ್ತಕ್ಕಂತಹದ್ದು ಇದು. ಈಗ ಜಿ.ಆರ್. ಸ್ವಾಮಿಗಳು ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುತ್ತಾ ಇದ್ದಾರೆ. ಅವರ ಆಗಮನ ಆಗ್ತಾ ಇದ್ದಂತೆ ಅವರು ನೀಡಿದಂತಹ ತುಳಸಿ ದಳವನ್ನು ಭಗವಂತನಿಗೆ ಸಮರ್ಪಿಸಿ ಈಗ ಅಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸುತ್ತಾರೆ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳ ಪಠಣದ ಮಧ್ಯದಲ್ಲಿ ಆ ಪಾರಾಯಣವನ್ನು ನಾವೆಲ್ಲರೂ ಕೇಳುತ್ತಾ ಅರ್ಚಕ ವರೇಣ್ಯರು ಮಾಡತಕ್ಕಂತಹ ಆ ಅಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರನ ಪೂರ್ಣ ಕೃಪೆಗೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾತ್ರರಾಗೋಣ. ಸುಂದರವಾದ ಮುಖಾರವಿಂದದಿಂದ ನಮ್ಮೆಲ್ಲರನ್ನ ಸಂತೋಷಗೊಳಿಸ್ತಾ ಇದ್ದಾನೆ ಕೋದಂಡಪಾಣಿ. ಅಂತಹ ಕೋದಂಡಪಾಣಿಯ ಪಾದಪದ್ಮಗಳನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಆಶ್ರಯಿಸಿ ಆ ಸ್ವಾಮಿಯ ಅಪಾರವಾಗಿರತಕ್ಕಂತಹ ಕೃಪೆಗೆ ನಾವೆಲ್ಲರೂ ಪಾತ್ರರಾಗೋಣ. ಪಕ್ಕದಲ್ಲಿಯೇ ಲಕ್ಷ್ಮಣಸ್ವಾಮಿಯೂ ಕೂಡ ಇರತಕ್ಕಂಥವರಾಗಿದ್ದಾರೆ. ಪಕ್ಕದಲ್ಲಿ ಸೀತಾದೇವಿ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ಆ ಸ್ವಾಮಿಯ ಸೇವೆಯಲ್ಲಿ ಹನುಮಂತ ದೇವರು ಕೂಡ ಇರತಕ್ಕಂಥವರು ಇದ್ದೇ ಇರ್ತಾರೆ. ಸಹಭೋಗ ಅನ್ನತಕ್ಕಂಥದ್ದನ್ನು ಶ್ರೀರಾಮಚಂದ್ರ ದೇವರು ಆ ಹನುಮಂತ ದೇವರಿಗೆ ನೀಡಿರತಕ್ಕಂತಹದ್ದು. ಧೂಪದೀಪಾದಿಗಳನ್ನು ತೋರಿಸಿ ಈ ಅಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಇನ್ನೇನು ಕೆಲವೇ ನಿಮಿಷಗಳಲ್ಲಿ ಪ್ರಾರಂಭಿಸುತ್ತಾರೆ. ಅತ್ಯಂತ ಶ್ರದ್ಧೆಯಿಂದ, ಭಕ್ತಿಯಿಂದ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾಲ್ಗೊಂಡು ಶ್ರೀರಾಮಚಂದ್ರನ ಕೋದಂಡ ಪಾಣಿಯ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗಿ ಧನ್ಯರಾಗೋಣ. ನನಾಥೋ ನನಾಥಃ ಎಂಬುದಾಗಿ ಆ ರಾಮನಿಲ್ಲದಿದ್ದರೆ ಇನ್ನೊಬ್ಬ ನಾಥ ಇಲ್ಲ. ಎಲ್ಲವೂ ಕೂಡ ಶ್ರೀರಾಮಚಂದ್ರನೇ. ಶ್ರೀರಾಮಚಂದ್ರೋ ದಯಾಲುಹು ಸರ್ವಸ್ವಮ್ಮೆ ಎಂಬುದಾಗಿ ತಿಳಿಸ್ತಾರೆ. ಅಂತಹ ಸರ್ವಸ್ವವಾಗಿರತಕ್ಕಂತಹ ಶ್ರೀರಾಮಚಂದ್ರನಿಗೆ ಫಲಕರ್ಪೂರ ನೀರಾಜನವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಸಮರ್ಪಿಸ್ತಾ ಇದ್ದಾರೆ. ಮಂಗಳಂ ಕೋಸಲೇಂದ್ರಾಯ ಮಹನೀಯ ಗುಣಾತ್ಮನೆ ಚಕ್ರವರ್ತಿ ತನೂಜಾಯ ಸಾರ್ವಭೌಮಾಯ ಮಂಗಳಂ ಎಂಬುದಾಗಿ ಆ ಸ್ವಾಮಿಗೆ ಮಂಗಳವನ್ನು ಪಾಡುತ್ತಾ ನಾವೆಲ್ಲರೂ ಕೂಡ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳೋಣ. ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳನ್ನು ಆರಂಭಿಸುತ್ತಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣದ ಮಧ್ಯದಲ್ಲಿ ಅಭಿಷೇಕ ಕಾರ್ಯಕ್ರಮ ಅನ್ನುವಂಥದ್ದು ಆರಂಭವಾಗ್ತಿದೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾಲ್ಗೊಂಡು ಸ್ವಾಮಿಯ ಪೂರ್ಣ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ರಾಮ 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 ಅನ್ನತಕ್ಕಂತಹ ನಾಮವನ್ನು ನಾವು ಜಪಿಸುತ್ತಾ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಸುಖ ಶಾಂತಿಗಳನ್ನು ಪಡೆದುಕೊಂಡು ಧನ್ಯರಾಗೋಣ. ರಾಮ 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 ಎಂಬೆರಡಕ್ಷರ ಪ್ರೇಮದಿ ಸಲಹಿತು ಸುಜನರನು. ಪ್ರೇಮದಿಂದ ಸಜ್ಜನರನ್ನು ಸಲಹಿರ್ತಕ್ಕಂತಹದ್ದು ರಾಮ ರಾಮ ಅನ್ನತಕ್ಕಂತಹ ನಾಮ. ಅಂತಹ ರಾಮನಾಮ ಜಪವನ್ನು ಮಾಡ್ತಾ ಈ ಕಪಿಲ ತೀರ್ಥದಲ್ಲಿ ನಡೀತಾ ಇರತಕ್ಕಂತಹ ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ಚಕ್ರಸ್ನಾನ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. ಸಭೂಮಿಂ ವಿಶ್ವದೋ ವೃತ್ವಾ ಅತ್ಯತಿಷ್ಠದ್ದಶಾಂಗುಲಂ ಪುರುಷ ಏವೇದಗಂ ಸರ್ವಂ ಯದ್ಭೂತಂ ಯಚ್ಚ ಭವ್ಯಂ ಉತಾಮೃತತ್ವಸ್ಯೇಷಾಣಃ ಯದನ್ನೇನಾತಿರೋಹತಿ ಏತಾವಾನಸ್ಯ ಮಹಿಮಾ ಅಥೋ ಧ್ಯಾಯಾಗಶ್ಚ ಪುರುಷಃ ಪಾದೋಸ್ಯ ವಿಶ್ವಭೂತಾನಿ ತ್ರಿಪಾದಸ್ಯಾಮೃತಂ ದಿವಿ. त्रिपादोर्ध्वमुदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युध्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिधः कृताः देवायज्ञन्तन्वानाः अबध्नन् पुरुषं वशम् तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुतः सम्भृतं वृषदाज्यम् पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः ऋतः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चो भयादतः द्वावो हजज्ञिरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं यतधुः कतिधा व्यकल्पयन् मुखङ्गिमस्य कौ बाहु कापूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरोदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णाद्योः समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदन यदास्ते धाता पुरस्ताद्यमुदाजहार शक्रः प्रविद्वान् प्रदिशश्च दस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते। यत्र पूर्वे साध्याः सन्ति देवाः। अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां वदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं प्रभुम् विश्वतः परमं नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महाज्ञेयं विश्वात्मानं परायणम् नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चित् जगद्यस्मिन् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमं व्ययं कविगुं समुद्रेन्दं विश्वशम्भुवम् पद्मकोशः प्रतीकाशगुं हृदयं चाप्यधोमुखम् अधो निष्ट्यापितस्यान्तु नाभ्यामुपरितिष्ठति हृदयं तद्विजानीयात् विश्वस्यायतनं महत् सन्ततकोशिलाभिस्तुलं भक्त्या घोषसन्निभम् तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्चिर्विश्वतो मुखः स्वाग्रभुग्विभजन् तिष्ठन्नारमधरः कविः सन्दापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशोकवत्तन्वे पीताभा स्यास्तनोपमा। तस्या शिखाया मध्ये परमात्मा व्यवस्थितः। स ब्रह्मा स शिवस्येन्द्रः सोऽक्षरः परमस्वराट्। ऋतगो सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम्। ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। विष्णोर्णकं वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसि यो अस्कभायदुत्तरगुं सधस्थं विचक्रमाणस्त्रेधोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोस्त्यत्रे स्थो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। तरस्य प्रियमभिपाथो अश्याम् नरो यत्र देवयवो मदन्ति उरुक्रमस्य सहि बन्धुरित्था। विष्णोः परे परमे मध्व उत्सः प्रतद्विष्णुस्तवते वीर्याय। मृगो न भीमः कुजरो गिरिष्ठाः यस्योषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा। परो मात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्दे। उभे ते विद्मरजसि पृथिव्या विष्णोरेव त्वम् परमस्य वृत्से। विचक्रमे पृथिवीमेष एताम् क्षेत्राय विष्णुर्मनुषे दशस्यन्। ध्रुवासो अस्य गिरयो जनासः उरुक्षितिगो सुजनिमा जगार। त्रिर्देवः पृथिवीमेष एताम् विचक्रमे शतर्चसं महित्वा। प्रविष्णुरस्तु तवसस्तवीयान् त्वेषगृह्यस्य स्थविरस्य नाम। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः। इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम्। समूढमस्य पागुंसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपानाभ्यः। ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे। इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदगोसदा पश्यन्ति सूरयः। दिवेव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागुंसः समिन्धते। विष्णोर्यत्परमं पदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह। तां महावह जातवेदो लक्ष्मीमनपगामिनीम्। यस्यां हिरण्यं विन्देयं पुरुषाणहम्। अश्वपूर्वां रथमध्यां हस्तिनाथ प्रबोधिनीम्। श्रियं देवीमुपह्वये श्रीर्मा देवेद्युषताम् तां सोऽस्मितां हिरण्यप्राकारामाद्राञ्ज्वलन्ते तृप्तान् तर्पयन्ते पद्मे स्थितां पद्मवर्णान्दामिहोपह्वये श्रियम् सनतां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्तिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरेषिणी ईश्वरीकं सर्वभूतानां दामिहोपह्वये श्रियम् मनसः काममागोतिं वाजः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्धु स्निग्धानि चिक्कितव समे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां युष्कर्णीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रिये जातश्रियानिरीयाय श्रियं वयो जरितृभ्यो दधाति श्रियं वसानामृतत्वमायं भवन्ति सत्यासामिधामितद्रो श्रिय एवैनं दच्छ्रियामा दधाति सन्ततमृजावषट्कृत्यं सन्धत्यै सन्धीयते प्रजया पशुभिः य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। भूमिर्भूम्नाद्योर्वरुणान्तरिक्षं महित्वा उपस्थे ते देव्यनितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गो पृश्निरक्रमेदसनन्मातरम् पुनः पितरम् च प्रयन् सुवः त्रिगुंशद्धाम विराजते वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः यद्वा क्रुद्धः परो वपमन्युना यदवत्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यङ्गी महोधरणी महोव्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिरिहा वायुमती जलशयनी श्रियन्धा राजा सत्यन्धोपरिमेधिनी स्वपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्धि च धीमहि तन्नो धरा प्रचोदयात्। धनुर्धरायै विद्महे सर्वसिद्धि च धीमहि तन्नो धरा प्रचोदयात्। रामाय राम भद्राय रामचंद्राय वेधसे नाथाय रघुनाथाय सीतायाः पतये नमः। कोदंडरामस्वामिने नमो नमः। ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕ ದೇವದೇವೋತ್ತಮ ದೇವತಾ ಸಾರ್ವಭೌಮನಾದಂತಹ ಶ್ರೀ ಮಹಾವಿಷ್ಣುವಿನ ಅವತಾರ ರಾಮಾವತಾರ, ರಾಮಾವತಾರಿಯಾಗಿರ್ತಕ್ಕಂತಹ ಆ ಜಗದೊಡೆಯ ಕೋದಂಡ ಪಾಣಿಯಾಗಿ ದುಷ್ಟರನ್ನು ಸಂಹಾರ ಮಾಡಿ ಲೋಕದಲ್ಲಿ ಶಿಷ್ಟ ಸಂರಕ್ಷಣೆಗಾಗಿ ಮಾನವಾವತಾರವನ್ನು ಪಡೆದು ಮಾನವ ಯಾವ ರೀತಿಯಾಗಿ ಜೀವನವನ್ನು ನಡೆಸಬೇಕು ಎಂಬುದಾಗಿ ನಡೆದು ತೋರಿಸಿ ಸಂದೇಶವನ್ನು ಲೋಕಕ್ಕೆ ನೀಡಿದಂತಹ ಆ ಅವತಾರ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಅವತಾರವಾಗಿದೆ. ಅಂತಹ ರಾಮಾವತಾರ ಕೋದಂಡ ಪಾಣಿಯ ಬ್ರಹ್ಮೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ, ಅದರ ಪರಿಸಮಾಪ್ತಿಯ ಅವಭೃತ ಸ್ನಾನ ಸಂದರ್ಭ ಇದು ಬಂದೊದಗಿದೆ. ಚಕ್ರಸ್ನಾನ ಎಂಬುದಾಗಿ ಕರೆಯುತ್ತಾರೆ. ಇಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ಸ್ವಾಮಿಗೆ ಅಭಿಷೇಕವನ್ನು ಮಾಡಿದ ನಂತರ ಈಗ ತುಳಸಿಯ ಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿದ್ದಾರೆ. ಒಂದು ದಳ ಶ್ರೀ ತುಳಸಿ ಬಿಂದು ಗಂಗೋದಕವ ಇಂದಿರಾರಮಣ ನಿನಗೆ ಅರ್ಪಿತವೆನಲು. ಆ ಭಗವಂತನಿಗೆ ತುಳಸಿಯ ದಳವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿದರೆ ಸಾಕಂತೆ, ಬಹಳ ಸಂತೋಷವನ್ನು ತಾನು ಪಡೆಯತಕ್ಕಂಥವನಾಗ್ತಾನೆ. ತುಳಸಿ ಇಲ್ಲದ ಪೂಜೆ ವಲ್ಲನೋ ಹರಿಗೊಳ್ಳನೋ. ಆ ಭಗವಂತ ತುಳಸಿ ಇಲ್ಲದ ಹಾಗೆ ಪೂಜೆಯನ್ನು ಮಾಡಿದ್ದು ಅಂತಾದರೆ ಆ ಪೂಜೆಯನ್ನು ಸ್ವೀಕಾರ ಮಾಡುವುದಿಲ್ಲ. ಸ್ವೀಕಾರ ಮಾಡ್ತಾ ಇದ್ದಾನೆ ಅಂತಂದರೆ ಅದು ತುಳಸಿ ಸಹಿತವಾಗಿರತಕ್ಕಂತಹ ಪೂಜೆಯನ್ನೇ. ಆದ್ದರಿಂದ ತುಳಸಿ ಸಹಿತವಾಗಿರತಕ್ಕಂತಹ ಪೂಜೆಯನ್ನು ಸಲ್ಲಿಸಬೇಕು. ಆ ಭಗವಂತನಿಗೆ, ಶ್ರೀ ಮಹಾವಿಷ್ಣುವಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯವಾಗಿರತಕ್ಕಂತಹ ಪತ್ರ ಅಂದರೆ ಅದು ತುಳಸಿಯ ದಳ. ಅಂತಹ ಆ ತುಳಸಿ ದಳದ ವಿಶಿಷ್ಟವಾದ ಸಮರ್ಪಣೆಗೆ ಅತ್ಯಂತ ಫಲ ಇರುವಾಗ ತುಳಸಿಯ ಮಾಲೆಯನ್ನೇ ಸಮರ್ಪಣೆ ಮಾಡಿದ್ದಾರೆ. ಆ ತುಳಸಿಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿರ್ತಕ್ಕಂಥ ತುಳಸಿಯ ದರ್ಶನ ಆಗ್ತಾ ಇದ್ದಂತೆಯೇ ಸಕಲ ವಿಧವಾದ ಪಾಪಗಳ ಹರಣ ಅನ್ನುವಂತಹದ್ದಾಗ್ತದಂತೆ. ನಕ್ಷತ್ರಾರತಿಯನ್ನು ನೀಡ್ತಾ ಇದ್ದಾರೆ. ಸಕಲ ದೃಷ್ಟಿ ದೋಷ ಪರಿಹಾರಾರ್ಥವಾಗಿ ನೀಡುವಂತಹ ಆರತಿ ಇದಾಗಿದೆ. ಮಂಗಳಂ ಕೋಸಲೇಂದ್ರಾಯ ಮಹನೀಯ ಗುಣಾತ್ಮನೆ ಚಕ್ರವರ್ತಿ ತನೂಜಾಯ ಸಾರ್ವಭೌಮಾಯ ಮಂಗಳಂ ಎಂಬುದಾಗಿ ಆ ಸ್ವಾಮಿಗೆ ಮಂಗಳವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾಡೋಣ. ರಾಮಾಯ ರಾಮಭದ್ರಾಯ ರಾಮಚಂದ್ರಾಯ ವೇಧಸೆ ನಾಥಾಯ ರಘುನಾಥಾಯ ಸೀತಾಯಾ ಪತಯೇ ನಮಃ. ನಮೋ ನಮೋ ನಾಥ ನಮೋ ನಮಸ್ತೆ, ನಮೋ ನಮೋ ರಾಮ ನಮೋ ನಮಸ್ತೆ, ಪುನಃ ಪುನಸ್ತೆ ಚರಣಾರವಿಂದಂ ನಮಾಮಿ ನಾಥೇತಿ ನಮನ್ಸರೆ ಮೇ, ನಮಾಮಿ ನಾಥೇತಿ ನಮನ್ಸರೆ ಮೇ. ಸರ್ವೇ ಜನಾ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು, ಸರ್ವೇಪಿ ಸುಖಿನಃ ಸಂತು, ಸರ್ವೇ ಸಂತು ನಿರಾಮಯಾಃ, ಸರ್ವೇ ಭದ್ರಾಣಿ ಪಶ್ಯಂತು, ಮಾ ಕಶ್ಚಿತ್ ದುಃಖ ಭಾಗ್ ಭವೇತ್. ಸ್ವಸ್ತಿ ಪ್ರಜಾಭ್ಯಃ ಪರಿಪಾಲಯಂತಾಂ ನ್ಯಾಯೇನ ಮಾರ್ಗೇಣ ಮಹಿಂ ಮಹಿಷಾಃ, ಗೋಬ್ರಾಹ್ಮಣೇಭ್ಯಃ ಶುಭಮಸ್ತು ನಿತ್ಯಂ, ಲೋಕಾಃ ಸಮಸ್ತಾಃ ಸುಖಿನೋ ಭವಂತು. ಕಾಲೇ ವರ್ಷತು ಪರ್ಜನ್ಯಃ ಪೃಥಿವೀ ಸಸ್ಯಶಾಲಿನಿ, ದೇಶೋಯಂ ಕ್ಷೋಭರಹಿತಃ, ಸಜ್ಜನಾಃ ಸಂತು ನಿರ್ಭಯಾಃ, ಅಪುತ್ರಿಣಃ ಪುತ್ರಿಣಃ ಸಂತು, ಪುತ್ರಿಣಃ ಸಂತು ಪೌತ್ರಿಣಃ, ಅಧನಾ ಸದನಾಃ ಸಂತು ಜೀವಂತು ಶರದಾಂ ಶತಂ ಎಂಬುದಾಗಿ ಲೋಕಕ್ಕೆ ಶುಭವನ್ನು ಕೋರುತ್ತಾ ಕೋದಂಡ ರಾಮ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಉತ್ಸವ ಬ್ರಹ್ಮೋತ್ಸವ ಚಕ್ರ ಸ್ನಾನದೊಂದಿಗೆ ಪರಿಸಮಾಪ್ತಿಯನ್ನು ಪಡಿತಾ ಇದೆ. ಚಕ್ರ ಸ್ನಾನದ ಮುಹೂರ್ತ ಬಂದೊದಗಿದೆ. ಅಧಿಕಾರಿಗಳಿಗೆ ಫಲಾದಿಗಳನ್ನು ನೀಡಿ ಈ ವಿಶಿಷ್ಟವಾದಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ವೈಖಾನಸ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ನಡೆಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಅದರ ನೇರ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿವಾಹಿನಿಯವರು ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಹಂಚಿಕೊಳ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯ ಜೀವಿಗಳು. ಶ್ರೀರಾಮಚಂದ್ರನ ಕೋದಂಡ ಪಾಣಿಯ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾದಂತಹವರು. ಇದು ವಿಶಿಷ್ಟವಾಗಿರತಕ್ಕಂತಹ ಈ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಕಪಿಲ ತೀರ್ಥದಲ್ಲಿ ಹಮ್ಮಿಕೊಳ್ಳಲಾಗಿದೆ. ಕಪಿಲ ತೀರ್ಥ, ಕಪಿಲ ಮಹರ್ಷಿಗಳು ಅತ್ಯಂತ ಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ಋಷಿಗಳು ತಪಸ್ಸನ್ನು ಗೈದು ಸಿದ್ಧಿಯನ್ನು ಪಡೆದುಕೊಂಡಿರ್ತಕ್ಕಂತಹ ಸ್ಥಾನ ಇದಾಗಿದೆ. ಇಲ್ಲಿಯೇ ಇರತಕ್ಕಂತಹ ಆ ಸ್ವಾಮಿ ಈಶ್ವರ ಕಪಿಲೇಶ್ವರ ಎಂಬುದಾಗಿ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿದ್ದಾನೆ. ಸಹಸ್ರ ಛದ್ರ ಅಭಿಷೇಕವನ್ನು ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗೋಣ. उदामृतत्वस्येशानः यदन्नेन दुरोहति एतावानस्य महिमा अतो ज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्थोदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् साधनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः स जातोऽत्यरक्ष्यत पश्चाद्धो विमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तोऽस्याभिराज्यम् ग्रीष्मयध्वशरद्धविः सप्तास्यासन्वरिधयः त्रिसप्तसमिधः कृताः देवायज्ञन्दन्वानाः अवधन्वृषं वशम् तैयज्ञं बर्हिषि प्रोक्षण् पुरुषं जातमग्रतः तेन देवाय यजन्त साध्यार्षयश्चये तस्माद्यज्ञात् सर्वहुरः सम्भृतं वृषभायम् अशोकस्तागश्चक्रे वायव्या आरण्यान् राम्याश्रये तस्माद् यज्ञात् सर्वहुरः बृहस्सामानयज्ञरे छन्दागोयज्ञरे तस्मात् तस्मादजायत। यस्मादश्वानायन्ता एकेशोभयादतः गावो हयग्रहे तस्मात् तस्मात् जानादावयः यत्पुरुषं व्यदधुः कथितां व्यकल्पयन् मुखं गोदाहो पावोरोपादावुच्यते ब्राह्मणस्य मुखमासीत् बाहोराजन्यः कृतः पौरोदरस्य यद्वैश्यः पद्भ्यागोषोऽद्रोऽजायत चन्द्रमामनघो जातः चक्षोः सूर्यो अजायत मुखारिन्द्रश्चानन्दाय सर्वस्वादिनाय सर्वस्य सर्वमेव हरिः ओम्. பழங்கொண்டு இங்கத்தன போதும் விளையாடு பழங்கொண்டு இங்கத்தன போதும் மறந்தாய் தாய் நீ பிறந்ததிலுவோ கண்டே பின்னையன் ஆஜியணி கடாரத்தில் வந்த கடிய சகல முறை அக்காரம்பாலில் கலந்து என்னை கொடுத்தையரட்டே இளம்பிள்ளை எழுப்பி கலைகள் தருவன் ஒளிகடலோதனில் கலைந்தனர் பாடந்த கலைந்தொரு மேல் வைத்தவன் என்பதனால் பிறர் கண்ணினை வாடாடை கட்டி கணிகளுதிர விரைந்து நம்பி நீ பிறந்த கோடை தொடிவினில் போக்க விடுதி அடைந்த பொன்மேல் திருநாள் அப்பெண்ணகானே திரு கண்ணபிரானை உகந்து பட்டால் விரால் அல்லவா மணிவேணி நிறத்தே கண்ணபிரானை உகந்து மனிதன் முதுவைக்கான் பட்டால் விரால் சொல்லவா உங்களாயிரவனந்தன் குருமணிரங்கவே எங்களாம் முருகையொக்கிட்டு என்னுடன் நெஞ்சமென்ன உங்களாயிரவனந்தன் குருமணிரங்கவே எங்களாம் முருகையொக்கிட்டு என்னுடன் நெஞ்சமென்ன கண்ணுகள் வைத்து மகிழ். மகிழாயர் வெண்ணமனாலால் நீராட்டமைத்து வைத்த தாய்களோடு போய் கண்ணுகள் வைத்து மறியோடு மகிழாயர் வெண்ணமனாலால் நீராட்டமைத்து வைத்த செங்குடையாய் திருநாள் திருவோணமின் கண்ணாளன் செய்யா கரையங்களாக்கி வைத்த செங்குடையாய் திருநாள் திருவோணமின் கண்ணாளன் செய்யா கரையங்களாக்கி வைத்த கண்ணாடி நாளை தொட்டு கண்ணில் மேம்பாய் नमो नमो नाथ नमो नमस्ते नमो नमो राम नमो नमस्ते। पुनः पुनस्ते चरणारविन्दं नमामि नाथेति नमन् सरे मे, नमामि नाथेति नमन् सरे मे। ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ಕೋದಂಡಪಾಣಯೇ ನಮೋ ನಮಃ. ಕೋದಂಡಪಾಣಿಯಾದಂತಹ ಕೋದಂಡರಾಮ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರತಕ್ಕಂತಹ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮ ಕಪಿಲತೀರ್ಥದಲ್ಲಿ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಆ ಮುಹೂರ್ತ ಬಂದೊದಗಿದೆ. ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ, ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದೇವೆ. ಅತ್ಯಂತ ಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ತೀರ್ಥ ಕಪಿಲತೀರ್ಥ. ಅಂತಹ ಕಪಿಲತೀರ್ಥದಲ್ಲಿ ಕೋದಂಡರಾಮ ಸ್ವಾಮಿಯ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮ ಅನ್ನತಕ್ಕಂತಹದ್ದು ಅತ್ಯಂತ ಪ್ರಾಶಸ್ತ್ಯವನ್ನು ಪಡೆದಿರತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮವಾಗಿದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡಂತಹ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯ ಜೀವಿಗಳು, ಸ್ವಾಮಿಯ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗ್ತಾ ಇದ್ದೇವೆ. ನಾವೆಲ್ಲರೂ ಕೂಡ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಈ ಕಪಿಲ ತೀರ್ಥಕ್ಕೆ ಎಲ್ಲರೂ ಕೂಡ ಬಂದಿದ್ದಾರೆ. ಎಲ್ಲರೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ. ಆ ಕಪಿಲ ತೀರ್ಥದ ಒಳಭಾಗದಲ್ಲಿ ತಾವು ಕೂಡ ಆ ಅವಭೃತ ಸ್ನಾನದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವುದರ ಮುಖಾಂತರ ಸಂಪೂರ್ಣ ಬ್ರಹ್ಮೋತ್ಸವದ ಫಲವನ್ನು ಪಡೆಯಬೇಕು ಅನ್ನತಕ್ಕಂತಹ ಆ ವಿಶಿಷ್ಟವಾದ ಫಲಾಕಾಂಕ್ಷಿಗಳಾಗಿ ಇಲ್ಲಿ ಬಂದಿರತಕ್ಕಂತಹದ್ದು. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ಉತ್ಸವ ಕೋದಂಡರಾಮ ಸ್ವಾಮಿಯ ವಾರ್ಷಿಕ ಬ್ರಹ್ಮೋತ್ಸವದಲ್ಲಿ ಚಕ್ರ ಸ್ನಾನ ಅನ್ನತಕ್ಕಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಾವು ತಿರುಪತಿಯಿಂದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರದೊಂದಿಗೆ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರ ಸೌಹಾರ್ದತೆಯಿಂದ ಇಂತಹ ಭಾಗ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಕೋದಂಡರಾಮ ಸ್ವಾಮಿಯ ಪರಮಾನುಗ್ರಹ ಹೀಗೆ ನಮ್ಮೆಲ್ಲರ ಮೇಲೆ ಸರ್ವದಾ ಇರಲಿ ಎಂಬುದಾಗಿ ಆ ಸ್ವಾಮಿಯಲ್ಲಿಯೇ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸೋಣ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದೇವೆ. ಸಮಾಯಾತ ಸಮಾಯಾತ ಯೇ ಯೇ ಮೋಕ್ಷ ಪದೇಚ್ಛವಃ. ಎಲ್ಲರೂ ಬನ್ನಿ, ಯಾರ್ಯಾರು ಮೋಕ್ಷವನ್ನು ಇಷ್ಟಪಡ್ತಾ ಇದ್ದೀರೋ ಎಲ್ಲರೂ ಕೂಡ ಬನ್ನಿ, ನಾನು ಕರೆದುಕೊಂಡು ಹೋಗ್ತೇನೆ ಎಂಬುದಾಗಿ ಶ್ರೀರಾಮಚಂದ್ರ ಎಲ್ಲ ದಿಕ್ಕು ವಿದಿಕ್ಕುಗಳಲ್ಲಿ ದೂತರನ್ನು ಕಳುಹಿಸಿ ಡಂಗುರವನ್ನು ಸಾರಿಸಿದನಂತೆ. ಆ ಒಂದು ವಿಶಿಷ್ಟವಾದ ಸನ್ನಿವೇಶವನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಸ್ಮರಿಸಿಕೊಳ್ಳಬಹುದು. ನಮ್ಮೆಲ್ಲರನ್ನ ಆಹ್ವಾನಿಸ್ತಾ ಇದ್ದಾನೆ ಜಗದೊಡೆಯ ಸ್ವಾಮಿ ಶ್ರೀರಾಮಚಂದ್ರ ಕೋದಂಡಪಾಣಿ. ತನ್ನ ಈ ಚಕ್ರ ಸ್ನಾನ ಅವಭೃತ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಪಾಲ್ಗೊಂಡಂತಹವರೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯಜೀವಿಗಳಾಗ್ತಾರೆ. ಇದರಲ್ಲಿ ನೋಡ್ತಕ್ಕಂತಹದ್ದರ ಮುಖಾಂತರವೂ ಕೂಡ ಪಾಲ್ಗೊಳ್ಳಬಹುದು. ಆ ಕಾರ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಮಾಡ್ತಾ ಇದ್ದೇವೆ. ಆ ಸುದರ್ಶನ ಚಕ್ರಕ್ಕೆ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸ್ತಾ ಇದ್ದಾರೆ. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ತುಳಸಿ ದಳವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಧೂಪದೀಪಾದಿಗಳನ್ನು ತೋರಿಸಿ ಮುಹೂರ್ತ ಬಂದೊದಗ್ತಾ ಇದ್ದಂತೆಯೇ ಆ ಚಕ್ರದಿಂದ ಸಹಿತರಾಗಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಆ ಕಪಿಲ ತೀರ್ಥದಲ್ಲಿ ಮುಳುಗು ಹಾಕ್ತಕ್ಕಂತಹದ್ದು ಅತ್ಯಂತ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಈ ಚಕ್ರ ಸ್ನಾನ ಕಾರ್ಯಕ್ರಮದ ನೇರ ಪ್ರಸಾರವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗ್ತಾ ಇದ್ದೇವೆ. ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ರಾಮಾಯ ರಾಮಭದ್ರಾಯ ರಾಮಚಂದ್ರಾಯ ವೇಧಸೆ ನಾಥಾಯ ರಘುನಾಥಾಯ ಸೀತಾಯಾಃ ಪತಯೇ ನಮಃ. ಸೀತಾಪತಿ ಶ್ರೀರಾಮಚಂದ್ರನ ಪಾದಪದ್ಮಗಳನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಆಶ್ರಯಿಸಿ ಧನ್ಯರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರನ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗೋಣ. ಮಂಗಳಂ ಭಗವಾನ್ ವಿಷ್ಣು ಮಂಗಳಂ ಮಧುಸೂದನಃ ಮಂಗಳಂ ಪುಂಡರೀಕಾಕ್ಷೋ ಮಂಗಳಂ ಗರುಡಧ್ವಜಃ ಮಂಗಳಂ ಕೋಸಲೇಂದ್ರಾಯ ಮಹನೀಯ ಗುಣಾಬ್ಧಯೇ ಚಕ್ರವರ್ತಿ ತನೂಜಾಯ ಸಾರ್ವಭೌಮಾಯ ಮಂಗಳಂ ವೇದವೇದಾಂತ ವೇದ್ಯಾಯ ಮೇಘಶ್ಯಾಮಲಮೂರ್ತಯೇ ಪುಂಸಾ ಮೋಹನ ರೂಪಾಯ ಪುಣ್ಯಶ್ಲೋಕಾಯ ಮಂಗಳಂ ವಿಶ್ವಾಮಿತ್ರಾಂತರಂಗಾಯ ಮಿಥಿಲಾ ನಗರೀಪತೇಃ ಭಾಗ್ಯಾನಾಂ ಪರಿಪಾಕಾಯ ಭವ್ಯರೂಪಾಯ ಮಂಗಳಂ ಪಿತೃಭಕ್ತಾಯ ಸತತಂ ಭ್ರಾತೃಭಿಃ ಸಹ ಸೀತೆಯ ನಂದಿತಾಖಿಲಲೋಕಾಯ ರಾಮಚಂದ್ರಾಯ ಮಂಗಳಂ ಎಂಬುದಾಗಿ ತ್ರಿಪಾದೋರ್ಧೋದೈತ್ ಪುರುಷಃ ಪಾದೋಸ್ಯೇಹ ಭವಾತ್ ಪುನಃ ತದೋ ವಿಶ್ವಂ ಚಕ್ರಾಮದ ಶಾಸನಾನಶನೆ ಅಭಿ ತಸ್ಮಾತ್ ವಿರಾಡಜಾಯತ ವಿರಾಜೋಧಿಪುರುಷಃ ಸುಜಾತೋತ್ಯರುಚ್ಕರ ಪಶ್ಚಾದ್ಭೋ ಮಮಥೋ ಪುರಃ ಯತ್ಪುರುಷೇಣ ಹವಿಷಾಃ ದೇವಾಯಜ್ಞಮದನ್ವದ ವಸಂತೋಹಸ್ಯಾಸೀರಾಜ್ಯಂ ಗ್ರೀಷ್ಮಯುದ್ಧಃ ಶರದ್ಧವಿಃ ಸಪ್ತಾಸ್ಯಾನ್ವರ್ಧಯಃ ಸಪ್ತ ಸಮಿಧಃ ಕೃತಾಃ ದೇವಾಯಜ್ಞಂ ತನ್ವಾನಾಃ ಅಬದ್ಧಂ ಪುರುಷಂ ವಶಂ ತನ್ಯಜ್ಞಂ ಬರ್ಹಿಷ ಪ್ರವೋಕ್ಷನ್ನ ಪುರುಷಂ ಜಾತಮಗ್ರತಃ. तेन देवायजन्त साध्यार्षयश्चये तस्माद्यज्ञात् सर्वहुरः सम्भृतं वृषराज्यं पशोगस्तागश्चक्रे वायव्यान् आरण्यां ग्राम्याश्चये तस्माद्यज्ञात् सर्वहुरः रसामानचक्रे छन्दागुं सचक्रे तस्मात् यजुस्तस्मार्जायत तस्मादश्वाः जायन्त एके च भजाततः गावोः चक्रे तस्मात् तस्माज्जाताः जावयः यत्पुरुषं यरथः कृधाव्यकल्पयन् मुखं गवस्य गौ बाहु कावोरो वारावच्केर ब्राह्मणाः स्य मुखमासीत् बाहुराजन्यः कृतः ऊरुरदस्य यद्वैश्यः पद्भ्यागं शूद्रो जायत चंद्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्याः शीरन्तरिक्षं शीर्ष्णोऽध्यो सुमूर्तता पद्भ्यां तथा लोकागुं कल्पयन् वेदाहमेतं महान्तं आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विहित्य धीरः नामान् कृत्वा भवधनजरास्ते धाता पुरस्ताद्यमराजहार शक्रः प्रविद्वान् प्रतिहस्रस्रः त्वमेवं विद्वान् अमृतः भवति यज्ञेन यज्ञ పైన ఒకసారి చూపిస్తాను ధర్మాన్ని ప్రథమాన్యాసన్ తే హనాకం మహిమానస్సంతే యత్ పూర్వేషాధ్యాసంత దేవాః ప్రజాప్త్యానంతరాజాయ సర్వస్తోమాది రాత్రౌత్తమమహర్భవతి సర్వస్యాప్త్యై సర్వస్య జిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి. అనంతరాజాయ సర్వస్తోమాదరాత్ర ఉత్తమమహర్భవతి సర్వస్యాప్త్యై సర్వస్య జిత్యై సర్వమేవ తేనాప్నోతి సర్వం జయతి. वरुणमावाहयामे प्रचेतनमावाहयामे रक्ताम्बरधरमावाह यारत्पतिमावाहया वरुणाय नमः इनमादनं वरुणाय नमः पाद्यं समर्पयामर्घ्यं समर्पयामि आचमनीं समर्पयामि वरुणाय नमः प्लोतवस्तोत्रियाभरण अलङ्करणार्थमक्षतान् समर्पयामि पुष्पमालिकान् समर्पयामि परिमलधूपमाग्रापयामि। वरुणाय नमः धूपमाग्रापयामि वरुणाय नमः दीपं दर्शयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि। ओम त्रिनेत्राय विद्महे पादहस्ताय धीमहि तन्नो प्रचोदयात्। वरुणाय नमः विराजनान्तं सर्वोपचारान् समर्पयामि। ఓం ृतञ्चजाबेर्दात्तवदोऽजायत ततो रात्रजायत ततः समुद्रो अर्णवः समुद्रादर्णवादर संवत्सरो अजायत अहोरात्राणि विदधद्विस्पर्शितोपति सूर्याचन्द्रमसो दाता यथा पूर्वमकल्पयत्। दिवं च पृथिवीं चान्तरिक्षमथोऽसवः यः पृथिव्यागुं रजत्वमान्तरिक्षे विरोधते इमागुं तदापो वरुणः पुरात्मकमर्षणः भव्ये भवनस्य गोप्ता एष पुण्यकृतान् लोकान् एष मृत्योर्हिरण्ययो यावा पृथिव्यो हिरण्मयगुं जगत्सृजगुं सुवः सनस्सवत्सगुं ददाति आर्तन्ज्वलति ज्योतिरहमस्मि ज्योतिज्वलति ब्रह्माहमस्मि व्योऽहमस्मि ब्रह्माहमस्मि। अहमेवाहं वां बृहन् कृष्याः अकार्यकार्यवकीर्णे त्रेणो पुरुणः वरुणोपामकमरणस्तस्मात् पापात् प्रमुच्यते ततो भूमित्वभागं रोदयत्स प्रवदन्ति धीराः पुनं दुर्णयः पुनं तवजवः पुनः एष पुण्यकृतान् लोकान् एष मृत्योर्हिरण्मयो या वा पृथिव्यो हिरण्मय गुंसगत्र च गुंसवः आर्द्रं ज्योतिज्वलमस्मि ज्योतिज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमेवाहं मां जुहोमि स्वाहा। पाप प्रमुच्यते स्वामिनः स्वस्य मन्त्रार्था सच्चा सफला सन्ति ते भवन्तो महान्तो निगृह्णन्तो तथास्तु। देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीपद क्षेत्राधिष्ठितस्य श्री सीता लक्ष्मण हनुमत् समेत कोदण्डरामस्वामिनः सार्वकामिक नवान्निक महोत्सव किञ्च नवमे हनिस्वामिनः औवृतोत्सव मुहूर्त सुमुहूर्तोऽस्तु ते सुप्रिय भवन्तो महान्तो निगृह्णन्तो तथास्तु। सुखिनो भवन्तु समस्ततन्मङ्गलानि सन्तु सत्यायेषा आदिडस्तन्तु। हरिचक्रमा चक्रमा हरिचक्रमा వక్రమైన ధనుజుల వక్కలించవో చక్రమా హరిచక్రమా చక్రమా హరిచక్రమా వక్రమైన ధనుజుల వక్కలించవో చక్రమా హరిచక్రమా చక్రమా హరిచక్రమా.